श्रीसूर्यस्तोत्रम्। ब्रह्मोवाच भगवन्तं भगकरं शान्तचित्तमनुत्तमं देवमार्गप्रणेतारं प्रणतोऽस्मि रविं सदा। शाश्वतं शोभनं शुद्धं चित्रभानुं दिवस्पतिं देवदेवेशमीशेषं प्रणतोऽस्मि दिवाकरं। सर्वदुःखहरं देवं सर्वदुःखहरं रविं वराननं वराङ्गं च वरस्थानं वरप्रदं वरेण्यं वरदं नित्यं प्रणतोऽस्मि विभावसुम्। अर्कमर्यमणं चेन्द्रं विष्णुमीशं दिवाकरं देवेश्वरं देवरतं प्रणतोऽस्मि विभावसुम्। य इदं शृणुयान्नित्यं ब्रह्मणोक्तं स्तवं परं स हि कीर्तिं परां प्राप्य पुनः सूर्यपुरं व्रजेत्। ब्रह्मोवाच भगवन्तं भगकरं शान्तचित्तमनुत्तमं देवमार्गप्रणेतारं प्रणतोऽस्मि रविं सदा। शाश्वतं शोभनं शुद्धं चित्रभानुं दिवस्पतिं देवदेवेशमीशेषं प्रणतोऽस्मि दिवाकरं। सर्वदुःखहरं देवं सर्वदुःखहरं रविं वराननं वराङ्गं च वरस्थानं वरप्रदं वरेण्यं वरदं नित्यं प्रणतोऽस्मि विभावसुम्। अर्कमर्यमणं चेन्द्रं विष्णुमीशं दिवाकरं देवेश्वरं देवरतं प्रणतोऽस्मि विभावसुम्। य इदं शृणुयान्नित्यं ब्रह्मणोक्तं स्तवं परं स हि कीर्तिं परां प्राप्य पुनः सूर्यपुरं व्रजेत्। ब्रह्मोवाच भगवन्तं भगकरं शान्तचित्तमनुत्तमं देवमार्गप्रणेतारं प्रणतोऽस्मि रविं सदा। शाश्वतं शोभनं शुद्धं चित्रभानुं दिवस्पतिं देवदेवेशमीशेषं प्रणतोऽस्मि दिवाकरं। सर्वदुःखहरं देवं सर्वदुःखहरं रविं वराननं वराङ्गं च वरस्थानं वरप्रदं वरेण्यं वरदं नित्यं प्रणतोऽस्मि विभावसुम्। अर्कमर्यमणं चेन्द्रं विष्णुमीशं दिवाकरं देवेश्वरं देवरतं प्रणतोऽस्मि विभावसुम्। य इदं शृणुयान्नित्यं ब्रह्मणोक्तं स्तवं परं स हि कीर्तिं परां प्राप्य पुनः सूर्यपुरं व्रजेत्। ब्रह्मोवाच भगवन्तं भगकरं शान्तचित्तमनुत्तमं देवमार्गप्रणेतारं प्रणतोऽस्मि रविं सदा। शाश्वतं शोभनं शुद्धं चित्रभानुं दिवस्पतिं देवदेवेशमीशेषं प्रणतोऽस्मि दिवाकरं। सर्वदुःखहरं देवं सर्वदुःखहरं रविं वराननं वराङ्गं च वरस्थानं वरप्रदं वरेण्यं वरदं नित्यं
प्रणतोऽस्मि विभावसुम् अर्कमर्यमणं चेन्द्रं विष्णुमीशं दिवाकरं देवेश्वरं देवरतं प्रणतोऽस्मि विभावसुम् य इदं शृणुयान्नित्यं ब्रह्मणोक्तं स्तवं परं स हि कीर्तिं परां प्राप्य पुनः सूर्यपुरं व्रजेत्। ब्रह्मोवाच भगवन्तं भगकरं शान्तचित्तमनुत्तमं देवमार्गप्रणेतारं प्रणतोऽस्मि रविं सदा शाश्वतं शोभनं शुद्धं चित्रभानुं दिवस्पतिं देवदेवेशमीशेषं प्रणतोऽस्मि दिवाकरं सर्वदुःखहरं देवं सर्वदुःखहरं रविं वराननं वराङ्गं च वरस्थानं वरप्रदं वरेण्यं वरदं नित्यं प्रणतोऽस्मि विभावसुम् अर्कमर्यमणं चेन्द्रं विष्णुमीशं दिवाकरं देवेश्वरं देवरतं प्रणतोऽस्मि विभावसुम् य इदं शृणुयान्नित्यं ब्रह्मणोक्तं स्तवं परं स हि कीर्तिं परां प्राप्य पुनः सूर्यपुरं व्रजेत्। ब्रह्मोवाच भगवन्तं भगकरं शान्तचित्तमनुत्तमं देवमार्गप्रणेतारं प्रणतोऽस्मि रविं सदा शाश्वतं शोभनं शुद्धं चित्रभानुं दिवस्पतिं देवदेवेशमीशेषं प्रणतोऽस्मि दिवाकरं सर्वदुःखहरं देवं सर्वदुःखहरं रविं वराननं वराङ्गं च वरस्थानं वरप्रदं वरेण्यं वरदं नित्यं प्रणतोऽस्मि विभावसुम् अर्कमर्यमणं चेन्द्रं विष्णुमीशं दिवाकरं देवेश्वरं देवरतं प्रणतोऽस्मि विभावसुम् य इदं शृणुयान्नित्यं ब्रह्मणोक्तं स्तवं परं स हि कीर्तिं परां प्राप्य पुनः सूर्यपुरं व्रजेत्। ब्रह्मोवाच भगवन्तं भगकरं शान्तचित्तमनुत्तमं देवमार्गप्रणेतारं प्रणतोऽस्मि रविं सदा शाश्वतं शोभनं शुद्धं चित्रभानुं दिवस्पतिं देवदेवेशमीशेषं प्रणतोऽस्मि दिवाकरं सर्वदुःखहरं देवं सर्वदुःखहरं रविं वराननं वराङ्गं च वरस्थानं वरप्रदं वरेण्यं वरदं नित्यं प्रणतोऽस्मि विभावसुम् अर्कमर्यमणं चेन्द्रं विष्णुमीशं दिवाकरं देवेश्वरं देवरतं प्रणतोऽस्मि विभावसुम् य इदं शृणुयान्नित्यं ब्रह्मणोक्तं स्तवं परं स हि कीर्तिं परां प्राप्य पुनः सूर्यपुरं व्रजेत्। ब्रह्मोवाच भगवन्तं भगकरं शान्तचित्तमनुत्तमं देवमार्गप्रणेतारं प्रणतोऽस्मि रविं सदा शाश्वतं शोभनं शुद्धं
चित्रभानुं दिवस्पतिं देवदेवेशमीशेषं प्रणतोऽस्मि दिवाकरं सर्वदुःखहरं देवं सर्वदुःखहरं रविं वराननं वराङ्गं च वरस्थानं वरप्रदं वरेण्यं वरदं नित्यं प्रणतोऽस्मि विभावसुम् अर्कमर्यमणं चेन्द्रं विष्णुमीशं दिवाकरं देवेश्वरं देवरतं प्रणतोऽस्मि विभावसुम् य इदं शृणुयान्नित्यं ब्रह्मणोक्तं स्तवं परं स हि कीर्तिं परां प्राप्य पुनः सूर्यपुरं व्रजेत्। ब्रह्मोवाच भगवन्तं भगकरं शान्तचित्तमनुत्तमं देवमार्गप्रणेतारं प्रणतोऽस्मि रविं सदा शाश्वतं शोभनं शुद्धं चित्रभानुं दिवस्पतिं देवदेवेशमीशेषं प्रणतोऽस्मि दिवाकरं सर्वदुःखहरं देवं सर्वदुःखहरं रविं वराननं वराङ्गं च वरस्थानं वरप्रदं वरेण्यं वरदं नित्यं प्रणतोऽस्मि विभावसुम् अर्कमर्यमणं चेन्द्रं विष्णुमीशं दिवाकरं देवेश्वरं देवरतं प्रणतोऽस्मि विभावसुम् य इदं शृणुयान्नित्यं ब्रह्मणोक्तं स्तवं परं स हि कीर्तिं परां प्राप्य पुनः सूर्यपुरं व्रजेत्। ब्रह्मोवाच भगवन्तं भगकरं शान्तचित्तमनुत्तमं देवमार्गप्रणेतारं प्रणतोऽस्मि रविं सदा शाश्वतं शोभनं शुद्धं चित्रभानुं दिवस्पतिं देवदेवेशमीशेषं प्रणतोऽस्मि दिवाकरं सर्वदुःखहरं देवं सर्वदुःखहरं रविं वराननं वराङ्गं च वरस्थानं वरप्रदं वरेण्यं वरदं नित्यं प्रणतोऽस्मि विभावसुम् अर्कमर्यमणं चेन्द्रं विष्णुमीशं दिवाकरं देवेश्वरं देवरतं प्रणतोऽस्मि विभावसुम् य इदं शृणुयान्नित्यं ब्रह्मणोक्तं स्तवं परं स हि कीर्तिं परां प्राप्य पुनः सूर्यपुरं व्रजेत्। ब्रह्मोवाच भगवन्तं भगकरं शान्तचित्तमनुत्तमं देवमार्गप्रणेतारं प्रणतोऽस्मि रविं सदा शाश्वतं शोभनं शुद्धं चित्रभानुं दिवस्पतिं देवदेवेशमीशेषं प्रणतोऽस्मि दिवाकरं सर्वदुःखहरं देवं सर्वदुःखहरं रविं वराननं वराङ्गं च वरस्थानं वरप्रदं वरेण्यं वरदं नित्यं प्रणतोऽस्मि विभावसुम् अर्कमर्यमणं चेन्द्रं विष्णुमीशं दिवाकरं देवेश्वरं देवरतं प्रणतोऽस्मि विभावसुम् य इदं शृणुयान्नित्यं ब्रह्मणोक्तं स्तवं परं
स हि कीर्तिं परां प्राप्य पुनः सूर्यपुरं व्रजेत्। ब्रह्मोवाच भगवन्तं भगकरं शान्तचित्तमनुत्तमं देवमार्गप्रणेतारं प्रणतोऽस्मि रविं सदा। शाश्वतं शोभनं शुद्धं चित्रभानुं दिवस्पतिं देवदेवेशमीशेषं प्रणतोऽस्मि दिवाकरं। सर्वदुःखहरं देवं सर्वदुःखहरं रविं वराननं वराङ्गं च वरस्थानं वरप्रदं वरेण्यं वरदं नित्यं प्रणतोऽस्मि विभावसुम्। अर्कमर्यमणं चेन्द्रं विष्णुमीशं दिवाकरं देवेश्वरं देवरतं प्रणतोऽस्मि विभावसुम्। य इदं शृणुयान्नित्यं ब्रह्मणोक्तं स्तवं परं स हि कीर्तिं परां प्राप्य पुनः सूर्यपुरं व्रजेत्। ब्रह्मोवाच भगवन्तं भगकरं शान्तचित्तमनुत्तमं देवमार्गप्रणेतारं प्रणतोऽस्मि रविं सदा। शाश्वतं शोभनं शुद्धं चित्रभानुं दिवस्पतिं देवदेवेशमीशेषं प्रणतोऽस्मि दिवाकरं। सर्वदुःखहरं देवं सर्वदुःखहरं रविं वराननं वराङ्गं च वरस्थानं वरप्रदं वरेण्यं वरदं नित्यं प्रणतोऽस्मि विभावसुम्। अर्कमर्यमणं चेन्द्रं विष्णुमीशं दिवाकरं देवेश्वरं देवरतं प्रणतोऽस्मि विभावसुम्। य इदं शृणुयान्नित्यं ब्रह्मणोक्तं स्तवं परं स हि कीर्तिं परां प्राप्य पुनः सूर्यपुरं व्रजेत्।